अथ श्रीगायत्री अष्टकम्। सुकल्याणीं वाणीं सुरमुनिवरैः पूजितपदां शिवामाद्यां वन्द्यां त्रिभुवनमयीं वेदजननीं रां शक्तिं स्रष्टुं विविधविधिरूपगुणमयीं भजेऽम्बां गायत्रीं परममृतमानन्दजननीं सत्त्वस्थामखिलदुःखदोषनिर्हरणीं सारां सुविमलतपोमूर्तिमतुलां श्रेष्ठामसुरसुरपूज्यां श्रुतिनुतां भजेऽम्बां गायत्रीं परममृतमानन्दजननीम् तपोनिष्ठामभीष्टामम्बजनमनसन्तापशमनीं दयामूर्तिं स्फूर्तिं यतिततिप्रसादैकसुलभां वरेण्यां पुण्यां तां निखिलभवबन्धापहरणीं भजेऽम्बां गायत्रीं परममृतमानन्दजननीं सदाराध्यां साध्यां सुमतिमतिविस्तारकरणीं विशोकामालोकां हृदयगतमोहान्धहरणीं परां दिव्यां भव्यामगमभवसिन्ध्वेकतरणीं भजेऽम्बां गायत्रीं परममृतमानन्दजननीम् अजां द्वैतां त्रैतां त्रिविधगुणरूपां सुविमलां तमोहन्त्रीं तन्त्रीं श्रुतिमधुरनादां रसमयीं महामान्यां धन्यां सततकरुणशीलविभवां भजेऽम्बां गायत्रीं परममृतमानन्दजननीम् जगद्धात्रीं प्रात्रीं सकलभवसंहारकरणीं सुवीरां धीरां तां सुविमलतपोराशिसरणीम् अनेकामेकां वैत्रयजगदधिष्ठानपदवीं भजेऽम्बां गायत्रीं परममृतमानन्दजननीम् प्रबुद्धां बुद्धां तां स्वजनयति जाड्यापहरणीं हिरण्यां गुण्यां तां सुकविजनगीतां सुनिपुणां सुविद्यां निरवद्यां कथगुणगाथां भगवतीं भजेऽम्बां गायत्रीं परममृतमानन्दजननीम् अनन्तां शान्तां यां भजितबुधवृन्द श्रुतिमयीं सुगेयां ध्येयां यां स्मरति हृदि नित्यं सुरपतिः सदा भक्त्या शक्त्या प्रणति यतिभिः प्रीतिवशगः भजेऽम्बां गायत्रीं परममृतमानन्दजननीम् शुद्धचित्तः पठेद्यस्तु गायत्री अष्टकं शुभम् अहो भाग्यो भवे लोके तस्य माता प्रसीदतु। ॐ तत्सत्।